स्वाहा इदं नमः स्वागिगन्धि सप्तयो हीराप्रणस्वा कृषेण स्वाहा अग्नजे सप्तहोत्रपदय इदं नमः पूर्णाहुतिमुत्तमां जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अधो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति नमः स्वाहा पूर्णप्रमुच्यते देवताभ्यां नमः स्वाहा पर्याप्त्यानन्तरायाय सर्वस्तोमोदरात्रमुत्तममहद्भवति सर्वस्याप्ते सर्वस्य जित्ते सर्वमेव तेनाप्नोति सर्वं जयति धूपमाग्रापयामि पश्चाद्भो भवतो पुरः यत्पुरुषेण हविषा देवायज्ञमतन्वता वसन्तो अस्यासीदाज्यं ग्रीष्मयुग्मः सरद्वतिः सप्तास्यासन् परिदयः त्रिसप्तसमिधकृताः देवायज्ञं तन्वानाः अबद्धं पुरुषं वशं तैयज्ञं बर्हिषि प्रोक्षन् पुरुषं जातवग्रतः तेन देवायजन्त स्वाध्याऋषयस्तये तस्माहद्यज्ञाः सर्वभूतः युचः सावानि जग्निरे छन्दागुंस जग्निरे तस्मात् यजुस्तस्मादजायत तस्मादश्वाजायन्त एकेषो भयानतः गावोह जग्निरे तस्माहज्जाता अजामयः यत्पुरुषं वदतुः यदिधाम्यकल्पयन् मुखङ्गवस्य गौबाहो शाभूरोपाधामुच्यते ब्राह्मणो अस्य मुखमासीत् बाहुराजन्यकृतः पूरोददश्य यद्वैश्यः पद्भ्यागुं सोद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षं शेष्णोऽध्योः समवर्तत पद्भ्यां भूमिदिशश्रोत्राः तथा लोकागुम् अकल्पयन् मेधाः वेदं पुरुषं महान्तम् आदित्यवर्णं तपसस्तु भारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा भगतन यदास्ते धाता पुरस्ताद्यमुदा जहार चक्रः प्रविद्वान् तदसस्ततस्रः तमेवं विद्वान् मृतिः भवति नान्यः पन्थायनाय विद्यते यज्ञेन यज्ञपगचन्त देवाः तानि धर्माणि प्रथमान्यासन् देहनाकं महिमानस्तदन्ते यत्र पूर्वे साध्याः सन्ति देवाः ॐ नमो नारायणाय अद्भ्यः सम्भूतपृथुम्बैरसाच्च विश्वकर्मणः समवर्तताधि तस्यत्पश्चाविदधद्रूपवेदे तत्पुरुषस्य विश्वमाजानवग्रे मेधाः वेदं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमृतिः भवति नान्यः पन्था विद्यते जनाय प्रजापतिश्चरति गर्भे अन्तः प्रजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति भेदसः यो देवेभ्य आतपति यो देवानां पुरोहितः ऊर्ध्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मणे इदं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वसे रिष्यते लक्ष्मीश्च पत्न्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यात्तम् इष्टं मनिषाण अमुं मनिषाण सर्वं मनिषाण ॐ तच्छय्योरावृणीमः गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्वनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शन्नो अस्तु द्विपते सञ्चतुष्पदे ॐ शान्तिः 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 हिरण्यवर्णां भरणीं सुभन्नरदुसृजां चन्द्रां हिरण्मयीं लक्ष्मीं जातभेदो महावः तां महावः जातभेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्धेयं गामश्वं पुरुषाणहम् अश्वपूर्वां रतमध्याम् अस्तिनाथप्रबोधिनीं श्रियं देवीमुपह्वजे श्रीर्मा देवे जुषतां वांसोऽस्मितां हिरण्यप्राकाराभार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां त्वामिहोपह्वजे श्रियं
चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवदुष्टावधानां तां पद्मनीभीं शरणमहं प्रपद्ये लक्ष्मीर्मेणस्य तां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोतबिल्वः तस्य बलार्दपसानुधन्तमायान्तराजाश्च बाह्या अलक्ष्मीः उपैतुमां वेदसखकीर्तिष्टमृणासः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमुद्धं दधातु मे क्षुत्पिपासाबलां ज्येष्ठा बलक्ष्मीर्नासजाम्यहम् अभूतिवसवृद्धिञ्च सर्वाण्यर्णतमे ग्रहात् गन्धद्वारां दुराधरिषां नित्यपुष्टां करीषिणीम् ईश्वरीगुं सर्वभूतानां त्वामिहोपक्वशे श्रियं मनसग्गामवाकूतिं वाचः सत्यपसीवहे पशूनागुं रूपवन्नः वजश्री श्रयतां यशः गर्धमेन प्रजाभूता वैशम्भवगर्धमा यजम्बासिग मे कुले मातरं पद्ममालिनीम् आपसृजन्तस्निग्धानि चिक्लेतवसमे गृहे न च भेवें मातरं श्रियं मासिग मे कुले आर्द्रां पुष्करणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातभेदो महावः आर्द्रां यक्करणीं वृष्टिं पिङ्गळां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातभेदो महावः तां महावः जातभेदो लक्ष्मी मनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योश्वान् विन्ध्येयं पुरुषानहं महादिग्भै च विद्महे विष्णुपत्ने च धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ शान्तिः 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 मेधादेवी जुषमाना नागा अद्विस्वाचि भद्रासु मनस्यमाना त्वया जुष्टानुदमानानानुरुक्तान् बृहत्पतेन विदते सुवीराः त्वया जुष्टऋषुर्भवति ते वित्तया ब्रह्मागतश्रीरुतत्वया त्वया जुष्टश्चित्रं विन्धते वसुसागो जुषस्वद्रविणो न मेधे मेधां इन्द्रो दधातु मेधां देवी सरस्वती मेधां मे अश्विना बुभागा दत्तां पुष्करस्रजा अप्सुरासु गजा मेधा गन्धर्वे सुजयन्मनः दैवीं मेधा सरस्वती सामा मेधा सुरभिर्जुषतागुस्वाहा आमा मेधा सुरभिर्विश्वरूपा हिरण्यवर्णा जगती च गम्य ऊर्जस्वती पयसा पिन्भवाना सामाहं मेधा सुप्रतीका दुषन्तां मयि मेधां मय प्रजां मयि यज्ञस्तेजो दधातु मयि मेधां मय प्रजां मयीन्द्रियं दधातु मयि मेधां मय प्रजां मय सूर्यो भ्राजो दधातु हंस हंसाय विद्महे परमं हंसाय धीमहि तन्नो हंस प्रचोदयात् ॐ जातवेदसे सुनवामशोभवनातीयतो मितः दिवेदः सनः परुषतु दुर्गानि विश्वानादेव सन्धुं दुरिता यज्ञिः सा भग्निवर्णां तपसा ज्वलन्तीं वैरोचने कर्मफलेषु दुष्टा दुर्गां देवीं शरणमहं प्रपद्ये सुदर्शतरसे नमः अग्ने त्वमानयाजो अस्मान् स्वस्ति हरति दुर्गाणि विश्वा पूष्यभृत्वे बहुलानभुर्भे भवाभोकायतनयाजसंयोः विश्वानिनो दुर्गः जातवेदं शन्धुन्नभापादुरितातिपर्षि अग्ने अत्रिवन्मनसा गृहाणो अस्माकं बोध्यविता तनूनाहं पृतनाचतकं सहमानमुग्रमग्निगुम्भुवेव परमास्तधस्ताहादो सनः परुषदुर्गान् विश्वाक्षामद्धेवो अतिदुरितात्यग्निः प्रज्ञोषिकमेढ्यो अध्वरेषु सनाच्छहोदा नव्यश्च सत्सि स्वाञ्चा अग्ने तनुवं विप्रजस्व स्मभ्यं च सौभगमागतस्व गोभिर्कृष्टमगिशो निषिक्तं तवेहेन्द्रविष्णो रणुसञ्चरेव नाकस्य पृष्ठमपि संवसानो वैष्णवीं लोक इह वादयन्तां कात्यायनाय विद्महे कन्याकुमार धीमहि तन्नो दुर्गे प्रचोदयात् मयीन्द्रियं दधातु मयि मेधां मय प्रजां मयि सूर्यो भ्राजो दधातु हंस हंस ॐ हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयात् शन्नो विद्मश्यं वरुणः शन्नो भवत्नर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नभो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि भूर्भुवस्सुवो भूर्भुवस्सुवो भूर्भुवस्सुवः देवताभ्यो नमो नमः स्वर्णाभिषेककाले धूपं समर्पयामि नमः स्वाहा।